शम्बुदश मुत्तस भगवतो समा शम्बुदस्रणं गच्छामि धम्मं शरणं गच्छामि संहं शरणं गच्छामि द्वितीयं शरणं गच्छामि

शिकापदं समादियामि समालयामि सा समादियामि सुपदं एतं कुसुम सन्तति पूजयामि मुन्दस्वश्रीपादसूरिः पूजेमि बुद्धम् कुसुमेन नयम् कुलेन मेतेन लवामि नोकम् उपम् निलायति यता इदम् मे कायो तथा याति विनाशभावम् न दीपेन तमदर्शिला रु कदसा बुधं पूजयामीदमोलदम सुबंधीका यवटला अनंत गुन गजीना सुबन्लीना गेनभूजयामी तथा गथम बुधमा केसंगंग सुबधतुन अ गातु थातुभबे लकाई जबुझ प प सपूरवरे नागोलु केततु पे सदे बुधा सबिंदे सकल दस दिसे केस लूमा दिधातु वंदे सबे पि बुधं दस बलुतं नमामि वंदामि चेत्यं सब सब ठाने सु पति पितं सारे विकदातु महाबुद्धि बुधरूपं सकलं सदा सकलबीजं विदुरयानं देवरूपं सुजीवं नील च पूगभिरदोषं गौरवन्नम् सुखाय अवचित्तं निभयकामं सुरतधर्मं सुप्रेमं विरतरजं सुजनमेतं भीमरावं सरामि भीमरावं सरामि भीमरावं सरामि

మునిరాజులయం వదంత ధమ్మ సమణకాయ